यह 8 श्लोकों वाला नीलकंठ स्तोत्र आपके दुर्भाग्य को भी झुकाने का सामर्थ्य रखता है। एक बार सुनना तो प्रारंभ करिए, उम्मीद मत खोना। आपको भी आगे नहीं पता जीवन में क्या मिलने वाला है। शिव की उपासना सर्वोत्तम स्तोत्र से करते रहिए। ऐसे स्तोत्र जन्म जन्मांतर भटकने के बाद किसी योग्य व्यक्ति को प्राप्त होते हैं। आप तक यह रत्न पहुंचा है, इसे छोड़िएगा मत। ऐसे दिव्य और रहस्यमय स्तोत्र स्तुतियां हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में श्री नीलकंठाय नमः कमेंट करना न भूले। आइए सुनते हैं श्री नीलकंठ नमः शिवायाष्टकम। ओम अथ श्री नीलकंठ नमः शिवायाष्टकम। नमो नमः कारण कारणाय जगन्मयाया हितपाशकाय त्वत्पादपद्माश्रितरक्षकाय श्रीनीलकण्ठाय नमः शिवाय। ध्यायन्ति ये त्वां यतयः स्तुवन्ति हृदं भुजे दीपसमप्रकाशम् नासाग्रविन्यस्तविलोचनाय श्रीनीलकण्ठाय नमः शिवाय। सर्गस्थितिध्वंसनकारणाय यमादियोगाष्टकसिद्धिदाय तपस्विनां शीघ्रफलप्रदाय श्रीनीलकण्ठाय नमः शिवाय। वेदादिरूपाय त्रिलोचनाय वेदान्तवेद्याय दिगम्बराय विभूतिशुभ्राय जटाधराय श्रीनीलकण्ठाय नमः शिवाय। उग्राय संसारभयापहाय ज्ञानप्रदाय सुखप्रदाय कालान्तकाय प्रलयानिलाय श्रीनीलकण्ठाय नमः शिवाय। विधातृरूपाय जगद्धिताय रमेशरूपाय सदाशिवाय अनन्तरूपाय चतुर्भुजाय श्रीनीलकण्ठाय नमः शिवाय। विश्वैकवन्द्याय कलाधराय समस्तलोकैकसमाश्रयाय कुठारपाशाङ्कुशपालिने च श्रीनीलकण्ठाय नमः शिवाय। शर्वाय सर्वप्रियकारणाय पिनाकिने बाणधराय तुभ्यं गौरीप्रियायाखिलपालकाय श्रीनीलकण्ठाय नमः शिवाय। इति स्तुत्वा महादेवं प्रणम्य च पुनः पुनः विदध्यूऋषयस्तत्र सुरः पद्माभुवादयः। नमो नमः कारणकारणाय जगन्मयाया हितपाशकाय त्वत्पादपद्माश्रितरक्षकाय श्रीनीलकण्ठाय नमः शिवाय। ध्यायन्ति ये त्वां यतयः स्तुवन्ति हृदं भुजे दीपसमप्रकाशम् नासाग्रविन्यस्तविलोचनाय श्रीनीलकण्ठाय नमः शिवाय। सर्गस्थितिध्वंसनकारणाय यमादियोगाष्टकसिद्धिदाय तपस्विनां शीघ्रफलप्रदाय श्रीनीलकण्ठाय नमः शिवाय। वेदादिरूपाय त्रिलोचनाय वेदान्तवेद्याय दिगम्बराय विभूतिशुभ्राय जटाधराय श्रीनीलकण्ठाय नमः शिवाय। उग्राय संसारभयापहाय ज्ञानप्रदाय सुखप्रदाय कालान्तकाय प्रलयानिलाय श्रीनीलकण्ठाय नमः शिवाय। विधातृरूपाय जगद्धिताय रमेशरूपाय सदाशिवाय अनन्तरूपाय चतुर्भुजाय श्रीनीलकण्ठाय नमः शिवाय। विश्वैकवन्द्याय कलाधराय समस्तलोकैकसमाश्रयाय कुठारपाशाङ्कुशपालिने च श्रीनीलकण्ठाय नमः शिवाय। शर्वाय सर्वप्रियकारणाय पिनाकिने बाणधराय तुभ्यं गौरीप्रियायाखिलपालकाय श्रीनीलकण्ठाय नमः शिवाय। इति स्तुत्वा महादेवं प्रणम्य च पुनः पुनः विदध्यूऋषयस्तत्र सुरः पद्माभुवादयः। नमो नमः कारणकारणाय जगन्मयायाहितपाशकाय त्वत्पादपद्माश्रितरक्षकाय श्रीनीलकण्ठाय नमः शिवाय। ध्यायन्ति ये त्वां यतयः स्तुवन्ति हृदं भुजे दीपसमप्रकाशं नासाग्रविन्यस्तविलोचनाय श्रीनीलकण्ठाय नमः शिवाय। सर्गस्थितिध्वंसनकारणाय यमादियोगाष्टकसिद्धिदाय तपस्विनां शीघ्रफलप्रदाय श्रीनीलकण्ठाय नमः शिवाय। वेदादिरूपाय त्रिलोचनाय वेदान्तवेद्याय दिगम्बराय विभूतिशुभ्राय जटाधराय श्रीनीलकण्ठाय नमः शिवाय। उग्राय संसारभयापहाय ज्ञानप्रदाय सुखप्रदाय कालान्तकाय प्रलयानिलाय श्रीनीलकण्ठाय नमः शिवाय। विधातृरूपाय जगद्धिताय रमेशरूपाय सदाशिवाय अनन्तरूपाय चतुर्भुजाय श्रीनीलकण्ठाय नमः शिवाय। विश्वैकवन्द्याय कलाधराय समस्तलोकैकसमाश्रयाय कुठारपाशाङ्कुशपालिने च श्रीनीलकण्ठाय नमः शिवाय। शर्वाय सर्वप्रियकारणाय पिनाकिने बाणधराय तुभ्यं गौरीप्रियायाखिलपालकाय श्रीनीलकण्ठाय नमः शिवाय। इति स्तुत्वा महादेवं प्रणम्य च पुनः पुनः विदध्यूऋषयस्तत्र सुरः पद्माभुवादयः। नमो नमः कारणकारणाय जगन्मयाया हितपाशकाय त्वत्पादपद्माश्रितरक्षकाय श्रीनीलकण्ठाय नमः शिवाय। ध्यायन्ति ये त्वां यतयः स्तुवन्ति हृदं भुजे दीपसमप्रकाशं नासाग्रविन्यस्तविलोचनाय श्रीनीलकण्ठाय नमः शिवाय। सर्गस्थितिध्वंसनकारणाय यमादियोगाष्टकसिद्धिदाय तपस्विनां शीघ्रफलप्रदाय श्रीनीलकण्ठाय नमः शिवाय। वेदादिरूपाय त्रिलोचनाय वेदान्तवेद्याय दिगम्बराय विभूतिशुभ्राय जटाधराय श्रीनीलकण्ठाय नमः शिवाय। उग्राय संसारभयापहाय ज्ञानप्रदाय सुखप्रदाय कालान्तकाय प्रलयानिलाय श्रीनीलकण्ठाय नमः शिवाय। विधातृरूपाय जगद्धिताय रमेशरूपाय सदाशिवाय अनन्तरूपाय चतुर्भुजाय श्रीनीलकण्ठाय नमः शिवाय। विश्वैकवन्द्याय कलाधराय समस्तलोकैकसमाश्रयाय कुठारपाशाङ्कुशपालिने च श्रीनीलकण्ठाय नमः शिवाय। शर्वाय सर्वप्रियकारणाय पिनाकिने बाणधराय तुभ्यं गौरीप्रियायाखिलपालकाय श्रीनीलकण्ठाय नमः शिवाय। इति स्तुत्वा महादेवं प्रणम्य च पुनः पुनः विदध्यूऋषयस्तत्र सुरः पद्माभुवादयः। नमो नमः कारणकारणाय जगन्मयाया हितपाशकाय त्वत्पादपद्माश्रितरक्षकाय श्रीनीलकण्ठाय नमः शिवाय। ध्यायन्ति ये त्वां यतयः स्तुवन्ति हृदं भुजे दीपसमप्रकाशं नासाग्रविन्यस्तविलोचनाय श्रीनीलकण्ठाय नमः शिवाय। सर्गस्थितिध्वंसनकारणाय यमादियोगाष्टकसिद्धिदाय तपस्विनां शीघ्रफलप्रदाय श्रीनीलकण्ठाय नमः शिवाय। वेदादिरूपाय त्रिलोचनाय वेदान्तवेद्याय दिगम्बराय विभूतिशुभ्राय जटाधराय श्रीनीलकण्ठाय नमः शिवाय। उग्राय संसारभयापहाय ज्ञानप्रदाय सुखप्रदाय कालान्तकाय प्रलयानिलाय श्रीनीलकण्ठाय नमः शिवाय। विधातृरूपाय जगद्धिताय रमेशरूपाय सदाशिवाय अनन्तरूपाय चतुर्भुजाय श्रीनीलकण्ठाय नमः शिवाय। विश्वैकवन्द्याय कलाधराय समस्तलोकैकसमाश्रयाय कुठारपाशाङ्कुशपालिने च श्रीनीलकण्ठाय नमः शिवाय। शर्वाय सर्वप्रियकारणाय पिनाकिने बाणधराय तुभ्यं गौरीप्रियायाखिलपालकाय श्रीनीलकण्ठाय नमः शिवाय। इति स्तुत्वा महादेवं प्रणम्य च पुनः पुनः विदध्यूऋषयस्तत्र सुरः पद्माभुवादयः। श्रीनीलकण्ठं नमः।